विशुद्धौ ते शुद्धा स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययो कान्त्या यान्त्याः शशिकिरणसारूप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विशुद्धौ ते शुद्धा स्फटिकविशदं व्योमजनकं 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 शिवं सेवे देवीम् अपि शिवसमानव्यवसिताम् शिवं सेवे देवीम् अपि शिवसमानव्यवसितां शिवं सेवे देवीम् अपि शिवसमानव्यवसितां शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्याः शशिकिरणसारोप्य सरणेः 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 विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विशुद्धौ ते शुद्धा स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्याः शशिकिरणसारोप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति।